गणपति परिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसम्। विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कण्ठदेशे विचित्रम् दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम्। दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दम् दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दम्। त्रिनयनयुतफाले शोभमाने विशाले मकुटमणिसुधाले मौक्तिकानां च जाले धवलकुसुममाले यस्य शीर्षसकाले गणपतिमभिवन्दे सर्वदा चक्रपाणिम्। वपुषि महति रूपं पीठमादौ सुदीपं ततुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं गजमितदलपद्मसंस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे। वरदविशदशस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसंस्थम्। शबलकुटिलशुण्डं चैकतुण्डं द्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम्। कल्पद्रुमाधस्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डम् बिभ्राणमत्यद्भुतचित्ररूपं यः पूजये तस्य समस्तसिद्धिः यः पूजये तस्य समस्तसिद्धिः। गणपति परिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम्। अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसम्। विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कण्ठदेशे विचित्रम् दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम्। दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दम्। दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दम्। त्रिनयनयुतफाले शोभमाने विशाले मकुटमणिसुधाले मौक्तिकानां च जाले। धवलकुसुममाले यस्य शीर्षसताले गणपतिमभिवन्दे सर्वदा चक्रपाणिम्। वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं। गजमितदलपद्मसंस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे। वरदविशदशस्तं दक्षिणं यस्य हस्तं सदयमभयदं तं चिन्तये चित्तसंस्थम्। शबलकुटिलशुण्डं चैकतुण्डं द्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम्। कल्पद्रुमाधस्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डम्। बिभ्राणमत्यद्भुतचित्ररूपं यः पूजये तस्य समस्तसिद्धिः, यः पूजये तस्य समस्तसिद्धिः। गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनी चक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारम्। अखिलमलविनाशं पाणिना हस्तपाशं कनकगिरिनिकाशं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसम्। विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कण्ठदेशे विचित्रम्। दधति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम्। दुरितगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दम्। दधति शशिसुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दम्। त्रिनयनयुतफाले शोभमाने विशाले मकुटमणिसुधाले मौक्तिकानां च जाले। धवलकुसुममाले यस्य शीर्षसताले गणपतिमभिवन्दे सर्वदा चक्रपाणिम्। वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं यस्य चोर्ध्वं त्रिकोणं। गजमितदलपद्मसंस्थितं चारुछद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे। वरदविशदशस्तं दक्षिणं यस्य हस्तं सदयमभयदं। तं चिन्तये चित्तसंस्थम्। शबलकुटिलशुण्डं चैकतुण्डं द्वितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम्। कल्पद्रुमाधस्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डम्। बिभ्राणमत्यद्भुतचित्ररूपं यः पूजये तस्य समस्तसिद्धिः, यः पूजये तस्य समस्तसिद्धिः।